श्रीमते रामानुजाय नमः। अतः बालमुकुन्दाष्टकम्। करारविन्देन पदारविन्दम् मुखारविन्दे विनिवेशयन्तम् वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। संहृत्य लोकान् वटपत्रमध्ये शयानमाद्यन्त विहीनरूपम् सर्वेश्वरं सर्वहितावतारं बालं मुकुन्दं मनसा स्मरामि। इन्दीवरश्यामलकोमलाङ्गम् इन्द्रादिदेवार्चितपादपद्मम् सन्तानकल्पद्रुममाश्रितानां बालं मुकुन्दं मनसा स्मरामि। लम्बालकं लम्बितहारयष्टिं शृङ्गारलीलाङ्कितदन्तपङ्क्तिं बिम्बाधरं चारु विशालनेत्रं बालं मुकुन्दं मनसा स्मरामि। शिक्ये निदायाद्यपयोधदीनि बहिर्गतायां रजनायिकायां भुक्त्वा यथेष्टं कपटेन सुप्तं बालं मुकुन्दं मनसा स्मरामि। कलिन्दजान्तास्थितकालियस्य फणाग्ररङ्गे नटनप्रियन्तं तत्पुच्छहस्तं शरदिन्दुवक्त्रं बालं मुकुन्दं मनसा स्मरामि। उलूखले भद्रमुदारशौर्यम् उत्तङ्गयुग्मार्जुन बङ्घलिङ्गम् उत्पल्लपद्मतय चारुनेत्रं बालं मुकुन्दं मनसा स्मरामि। आलोक्य मातुर्मुखमाधरेण स्तन्यं पिबन्तं सरसीरुहाक्षं सच्चिन्मयं देवमनन्तरूपं बालं मुकुन्दं मनसा स्मरामि। इति बालमुकुन्दाष्टकम्। श्रीकृष्णार्पणमस्तु।